हरिः ओम श्री गुरुभ्यो नमः. These shlokas are recorded by separating the stanza word by word for easy learning. Please share your feedback in the comment. Kindly subscribe and share to others. Om Namo Bhagavate Vasudevaya. Om Namo Narayanaya. श्रीमन्नारायणीयं दशकं 30 श्लोका 9. आनीतम् आशु आनीतम् आशु आनीतमाशु आनीतमाशु भृगुभिः भृगुभिः महसा अभिभूतैः महसा अभिभूतैः भृगुभिर्महसाभिभूतैः भृगुभिर्महसाभिभूतैः आनीतमाशु भृगुभिर्महसाभिभूतैः आनीतमाशु भृगुभिर्महसाभिभूतैः त्वां रम्यरूपम् असुरः पुलक आवृत अङ्गः असुरः पुलक आवृत अङ्गः त्वां रम्यरूपमसुरः पुलकावृताङ्गः त्वां रम्यरूपमसुरः पुलकावृताङ्गः आनीतमाशु भृगुभिर्महसाभिभूतैः त्वां रम्यरूपमसुरः पुलकावृताङ्गः आनीतमाशु भृगुभिर्महसाभिभूतैः त्वां रम्यरूपमसुरः पुलकावृताङ्गः भक्त्या समेत्य सुकृती परिणिज्य पादौ भक्त्या समेत्य सुकृती परिणिज्य पादौ तत्तोयम् अन्वधृत मूर्धनि तीर्थतीर्थं तक्तोयमन्वधृत मूर्धनि तीर्थतीर्थं भक्त्या समेत्य सुकृती परिणिज्य पादौ तक्तोयमन्वधृत मूर्धनि तीर्थतीर्थं भक्त्या समेत्य सुकृती परिणिज्य पादौ तक्तोयमन्वधृत मूर्धनि तीर्थतीर्थम् आनीतमाशु भृगुभिर्महसाभिभूतैः त्वां रम्यरूपमसुरपुलकावृताङ्गः भक्त्या समेत्य सुकृती परिणिज्य पादौ तक्तोयमन्वधृत मूर्धनि तीर्थतीर्थम् आनीतमाशु भृगुभिर्महसाभिभूतैः त्वां रम्यरूपमसुरः पुलकावृताङ्गः भक्त्या समेत्य सुकृती परिणिज्य पादौ तक्तोयमन्वधृत मूर्धनि तीर्थतीर्थम् आनीतमाशु भृगुभिर्महसाभिभूतैः त्वां रम्यरूपमसुरः पुलकावृताङ्गः भक्त्या समेत्य सुकृती परिणिज्य पादौ तक्तोयमन्वधृतमूर्धनि तीर्थतीर्थम् आनीतमाशु भृगुभिर्महसाभिभूतैः त्वां रम्यरूपमसुरः पुलकावृताङ्गः भक्त्या समेत्य सुकृती परिणिज्य पादौ तक्तोयमन्वधृतमूर्धनि तीर्थतीर्थम्